नम्बोदरस्य कार्षीवरप्तगानेन नमो मनोन्मनाय नमः श्री पार्वती राज्य नंदन चागविलो गजगन्निकः नम्बोदरस्य विकटो कल्याणोत्सव नहायितः कार्षीवरप्तगानेन वृषभेन इदामहे नन्दिकेतनौ सम्पूज्य ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः स्वरबोधमनाय नमो मनोन्मनाय नमः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म लोकाः समस्ताः प्रकल्पमानमुपकल्प्यं श्रीदेवपदीयभाजत्सम्भोगं भोगा चित्रकेतुप्रभानाभान् संवहानः ज्योतिष्काकस्तेजस्वानाटवक्रस्यवन्नभितमन्नो रोदना लोकाः समस्ताः सुखिनो भवन्तु ईश्वरानुग्रह प्रसादति नम्बोदरस्य कार्षीवरप्तगानेन नमो मनोन्मनाय नमः श्री पार्वती राज्य नंदन चागविलो गजगन्निकः नम्बोदरस्य विकटो कल्याणोत्सव नहायितः कार्षीवरप्तगानेन वृषभेन इदामहे नन्दिकेतनौ सम्पूज्य ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः स्वरबोधमनाय नमो मनोन्मनाय नमः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म लोकाः समस्ताः प्रकल्पमानमुपकल्प्यं श्रीदेवपदीयभाजत्सम्भोगं भोगा चित्रकेतुप्रभानाभान् संवहानः ज्योतिष्काकस्तेजस्वानाटवक्रस्यवन्नभितमन्नो रोदना लोकाः समस्ताः सुखिनो भवन्तु ईश्वरानुग्रह प्रसादति